सर्वोऽयं देहे सर्वस्य भारत तस्मात् सर्वाणि भूतानि न त्वं शोचितुमर्हसि नेहाविक्रमनाशोऽस्ति प्रत्यवायो न विद्यते स्वल्पमपि यस्य धर्मस्य त्रायते महतो भयात् व्यवसायात्मिका बुद्धिः एकेहा कुरुनन्दना बहुशाखामयन्तश्च बुद्धायो व्यवसायिनः भोगेश्वर्यप्रसक्तानां तया परितचेतसां व्यवसायात्मिका बुद्धिः समाधो न विधीयते त्रैगुण्या विषया वेदा निस्त्रैगुण्यो भवार्जुन निर्वाणो नित्यसत्त्वस्थो निर्योगक्षेम आत्मवान् यावानर्थ उदापाने सर्वथा संप्लुतोदके तावान् सर्वेषु वेदेषु ब्राह्मणस्यापि जानतः ध्यायतो विषयान् पुंसः सङ्गास्तेषु उपजायते सङ्गात् संजायते कामः कामात् क्रोधो विजायते कामात् क्रोधो विजायते क्रोधात् भवति सम्मोहः सम्मोहात् स्मृतिविभ्रमः स्मृतिभ्रंशात् बुद्धिनाशो बुद्धिनाशात् प्रणश्यति यदा यदा हि धर्मस्य ग्लानिर्भवति भारत अभ्युत्थानमधर्मस्य तदात्मानं सुजाम्यहम् परित्राणाय साधूनां विनाशाय च दुष्कृतां धर्मसंस्थापनार्थाय सम्भवामि युगे युगे ब्रह्मार्पणं ब्रह्महवि ब्रह्मज्ञो ब्रह्मणाहुतं ब्रह्मैव तेन कर्तव्यं ब्रह्मकर्म समाधिना श्रद्धावान् लभते ज्ञानं तत्परः संयतेन्द्रियः ज्ञानं लब्धपरं शान्तिम् अचिरेणाधिगच्छति विद्याविनयसम्पन्ने ब्राह्मणे कविहस्तिनि सुनी चैव सुपाके च पण्डितः समदर्शिनः मनुष्याणां शास्त्रेषु कश्चिन्नवति सिद्ध्यये यततामपि सिद्धानां कश्चिन्नारेति तत्त्वतः मत्तः परतरं नान्यत् किञ्चिदस्ति धनञ्जय मयि सर्वमिदं प्रोक्तं सूत्रे मणिगणा इव दैवी हैषा गुणा मायि मम माया दुरत्वया मामेव ये प्रपद्यन्ते मायामेका तरन्ति ते कामस्यैस्तैः प्रज्ञानं प्रपद्यन्ते अन्यदेवतः तां तां नियममास्ताय प्रकृत्या स्वया यो यो यां यां तनुं भक्तः श्रद्धाया अचितं इच्छति तस्य फलं श्रद्धां तमेव विददाम्यहम् अन्तकाले च मामेव त्वरन्मुक्ता कलेवरं या प्रयाति समद्भावं याति नास्त्यत्र संशयः मामुपत्ते पुनर्जन्म दुःखालयम् अशाश्वतं नाभवन्ति महात्मानः सत्सिद्धिं परमं गतः पत्रं पुष्पं फलं तोयं यो मे भक्त्या प्रयच्छति तदहं भक्तियोगार्थम् अश्नामि प्रयतात्मनः श्रीभगवानुवाच भूय एवा महाबालो शृणु मे परमं वचः यत्तेऽहं प्रीयमाणाय वक्ष्यामि तवान्यया न मे विदुरुशूरगणाः प्रभवं नामहर्षयः अहमादिदेवानां महर्षीणां च सर्वतः यो मामजमनादिं च व्यक्तिलोका महेश्वरम् असम्पूर्णसमर्थेषु सर्वपापैः प्रमुच्यते बुद्धिर्ज्ञानमसम्मोहः क्षमा
यशे तपोदानं यशो यशः भवन्ति भावभूतानां मत्त एवा प्रतप्मितः महर्षे सप्तपूर्वे चत्वारो मानवस्तथा मध्वारो मानसा जाता येषां लोक इमा प्रजा अहं सर्वस्य प्रभवो मत्त सर्वा प्रवर्तते इति मत्वा भजन्ते मां बुद्धभावा समन्वितः मच्चित्ता मच्चित्तः प्राणा बोधयन्ता परस्परं कथयन्तश्च मां नित्यं तुष्यन्ति च रमन्ति च तेषां सततयुक्तानां भजन्तं प्रीतिपूर्वकं ददामि बुद्धियोगं तं येन मामुपयन्ति ते तेषामेवानुकम्पार्थम् अहम् अज्ञानजं तमः नाशयामि आत्मभावस्तो ज्ञानदीपेन भास्वता अहम् आत्मा गुणाकेशा सर्वभूतासुरक्षितः अहमादिष्टमध्यष्ट दुःखानामन्त एव च वेदानां सामवेदोऽस्मि देवानामस्मि वासवः इन्द्रियाणां मनश्चास्मि भूतानामस्मि चेतना श्रीभगवानुवाच ऊर्ध्वमूलमधःशाखम् अश्वत्थं प्राहुरव्ययं छन्दांसि यस्य पर्णानि यस्तं वेद स वेद